नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः 18तमः श्लोकः अहमत्र पठामि। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनिचैव स्वभागे च पण्डितः समदर्शिनः। अथ श्लोकस्य पदच्छेदः। विद्याविनयसम्पन्ने ब्राह्मणे गवि हस्तिनि शुनि च एव स्वभागे च पण्डिताः समदर्शिनः। अनन्तरं श्लोकस्य अन्वयः। विद्याविनयसम्पन्ने ब्राह्मणे गवि हस्तिनि शुनि च स्वभागे च एव पण्डिताः समदर्शिनः। अन्ते श्लोकस्य सारांशश्च। विद्वांसं विनयान्युतं च ब्रह्मज्ञानिने ब्राह्मणे पशौ गजौ शुनगे श्वामांसभाजिनि चण्डाले च आत्मज्ञानिनः पण्डिताः समदृष्टिं कुर्वन्ति इति श्लोकस्य सारांशः। धन्यवादः।